सर्वलोकैकजननी सर्वाभीष्टफलप्रदे रक्ष मां क्षुद्रजालेभ्यः पातकेभ्यश्च सर्वदा। जगद्धिते जगन्नेत्री जगन्मातर्जगन्मयी जगद्धुरितजालेभ्यो रक्ष मामहितं हरा। वाङ्मनः कायकरणैर्जन्मान्तरशतार्जितं पापं नाशाय देवेशी पाहि मां कृपयानिशम्। जन्मान्तरसहस्रेषु यत्कृतं दुष्कृतं मया तन्निवारय मां पाहि शरण्ये भक्तवत्सले। मया कृतान्यशेषाणि मदीयैश्च कृतानि च पापानि नाशय स्वाध्या पाहि मां परदेवते। ज्ञानाज्ञानकृतैः पापैः साम्प्राप्तं दुरितं क्षणात् निवारय जगन्मातरखिलैरनिवारितम्। असत्कार्यनिवृत्तिं च सत्कार्यस्य प्रवर्तनं देवतात्मानुसन्धानं देहि मे परमेश्वरी। सर्वावरणविद्यानां सन्धानेनानुचिन्तनं देशिकां गृह्स्मृतिं चैव देहि मे जगदीश्वरी। अनुस्यूतपरब्रह्मानन्दामृतनिषेवनम् अत्यन्तनिश्चलं चित्तं देहि मे परमेश्वरी। सदाशिवाद्यैर्ध्यात्यन्तैः देवताभिर्मुनीश्वरैः उपासितं पदं यत्तदेहि मे परमेश्वरी। इन्द्रादिभिरशेषैश्च देवैरसुरराक्षसैः कृतं विघ्नं निवार्याशु कृपया रक्ष रक्ष माम्। आत्मानमात्मानः स्निग्धमाश्रितं परिचारिकं द्रव्यदं बन्धुवर्गं च देवेशी परिरक्षणः उपासकस्य यो यो मे यदा शक्यानुकूलकृत् सुहृदं रक्षतं नित्यं द्विषं तमनुकूलया। दैहिकान्नाना हेतुकात् केवलाद्भयात् पाहि मां प्रणतापत्तिभञ्जने विश्वलोचने। नित्यानन्दमयं सौख्यं निर्मलं निरूपादिकं देहि मे निश्चलां भक्तिं निखिलाभीष्टसिद्धिदे। यस्मया सकलोपायैः करणीयमितः परं तत्सर्वं बोधयस्वाम्भा सर्वलोकहिते रते। प्रदेहि बुद्धियोगं तं येन त्वामुपयाम्यहं कामानां हृद्यसंरोहं देहि मे कृपयेश्वरी। भवाब्धे पतितं भीतमनाथं दीनमानसम् उद्धृत्य कृपया देवी निदेहि चरणाम्बुजे। इति श्रीबालरक्षास्तोत्रं सम्पूर्णम्।